नमस्ते अत्वायुधायानातताय दृष्टवे उभाभ्यामुदते नमो भावभ्यां तव जन्मने परिते धन्मनो हेतिरस्मान् नृणात्वेश्वरः अतो ये शुद्धिस्तवारे अस्मदिदेहम् नमस्ते अस्तु भगवद्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकार्तिकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्त्यपदये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सत्पिञ्जराय द्विषीमते पतीनां पदये नमो नमः बभ्रुषाय विव्याधिनेन्द्राणां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्य हेत्वैकटां पदये नमो नमो रुद्राय तथाभिने क्षेत्राणां पदये नमो नमः सूताय हन्तिनां पदये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पदये नमो नमः कृष्णवीताय धावते सत्त्वनां पदये नमः नमः सामानाय दिव्याधिनां पदये नमो नमः कवपाय निषङ्गिणे सेनानां पदये नमो नमो निषङ्गिणे श्रुतिमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते सायूनां पदये नमो नमो निचेरवे परचरायारण्यानां पदये नमो नमः सकाविभ्योऽधिकां दस्योमुष्णतां पदये नमो नमो वर्मिणे च वरोधिने च नमो कृष्णने च कवचिने च नमः श्रुताय च श्रुतधेनाय च नमो दुन्दुभ्याय च नन्द्याय च नमो दृष्टवे च